श्रीमद्वाल्मीकिरामायणं युद्धकाण्डम् 11 सर्गः। स बभूव कृशः राजा मैथिलीकाममोहितः असन्मानाच्च सुहृदां पापः पापेन कर्मणा अतीव कामसम्पन्नः वैदेहीमनुचिन्तयन् अतीतसमये काले तस्मिन् वै युधिरावणः अमात्यैश्च सुहृद्भिश्च प्राप्तकालम् अमन्यथ स हेमजालविततं मणिविद्रुमभूषितम् उपगम्य विनीत अश्वमारुरोह महारथं तम् आस्थाय रथश्रेष्ठं महामेघसमस्वनं प्राययौ रक्षसां श्रेष्ठः दशग्रीवः सभां प्रति अचीचर्मधरा योधाः सर्व आयुधधराः ततः राक्षसेन्द्रस्य पुरस्तात् सम्प्रतस्थिरे नानाविकृतवेषाश्च नानाभूषणभूषिताः पार्श्वतः पृष्ठतश्च येनं परिवार्य ययुः तदा रथैश्च अतिरथाः शीघ्रं मत्तैश्च वरवारणैः अनुत्पेतुः दशग्रीवम् आक्रीडद्भिः च वाजिभिः गदा परिगहस्ताश्च शक्तितोमरपाणयः परश्वधराश्च अन्ये तथा अन्ये शूलपाणयः ततस्तूर्यसहस्राणां संजज्ञे निस्वनो महान् तुमुलः शङ्खशब्दश्च सभां गच्छति रावणे स नेमिघोषेण महान् सहसा अभिनिनादयन् राजमार्गं श्रियाजुष्टं प्रतिपेदे महारथः विमलं च आतपत्रं च प्रगृहीतम् अशोभत पाण्डुरं राक्षसेन्द्रस्य पूर्णस्थारादिपो यथा हेम मञ्जरिगर्भे च शुद्धस्फटिकविग्रहे चामरव्यजने तस्य रेजतुः सव्यदक्षिणे ते कृत अञ्जलयः सर्वे रथस्थं पृथिवी स्थिताः राक्षसश्रेष्ठं शिरोभिः तं ववन्दिरे राक्षसैः स्तूयमानः सञ्ज्य आशीर्भिः अरिन्दमः आससाद महातेजाः सभां विरचितां तदा सुवर्णरजत आस्तीर्णां विशुद्धस्फटिकान्तरां विराजमानः वपुषा रुक्मपट्ट उत्तरच्छदां तां पिशाचशतैः षड्भिः अभिगुप्तां सदा प्रभां प्रविवेश महातेजाः सुकृतां विश्वकर्मणा तस्यां तु वैडूर्यमयं प्रियक अजिनसंवृतं महत्सा उपाश्रयं बेजे रावणः परम आसनं ततः शशास ईश्वरवत् दूतान् लघुपराक्रमान् समानयत मे क्षिप्रं इह एतान् राक्षसान् इति कृत्यमस्ति महज्जाने कर्तव्यम् इति शत्रुभिः राक्षसाः तद्वच श्रुत्वा लङ्कायां परिचक्रमुः अनुगेहम् अवस्थाय विहारशयनेषु च उद्यानेषु च रक्षांसि चोदयन्तः हि अभीतवत् ते रथान्तचराः एके दृप्तान् एके दृढान् हयान् नागान् एके अधिरुरुहुः जग्मुः च एके पदातयः सा पुरी परम आकीर्णां रथकुञ्जरवाजिभिः सम्पतद्भिः विरुरुचे गरुत्मद्भिः इव अम्बरं ते वाहनानि अवस्थाय यानानि विविधानि च सभां पद्भिः प्रविविशुः सिंहा गिरिगुहाम् इव राज्ञः पादौ गृहीत्वा तु राज्ञा ते प्रतिपूजिताः पीठेषु अन्ये भृजीषु अन्ये भूमौ केचित् उपाविशन् ते समेते सभायां वै राक्षसा राजशासनात् यथा अर्हम् उपतस्तुः ते रावणं राक्षसाधिपं मन्त्रिणश्च यथा मुख्याः निश्चित अर्थेषु पण्डिताः अमात्याश्च गुणोपेताः सर्वज्ञा बुद्धिदर्शनाः समीयुः तत्र शतशः शूराश्च बहवः तथा सभार्यां हेमवर्णायां सर्वार्थस्य सुखाय वै ततो महात्मा विपुलं सुयुग्यं रथं वरं हेम विचित्रित अङ्गं शुभं समास्ताय ययौ यशस्वी विभीषणः संसदम् अग्रजस्य स सूर्यजाया अवरजः शशंस
स पूर्वजाया अवरजः शशंस नाम अथ पश्चात् चरणौ भवन्दे शुक्रः प्रहस्तश्च तथैव तेभ्यः ददौ यथार्हं पृथक् आसनानि सुवर्णनानां मणिभूषणानां सुवाससां संसदि राक्षसानां तेषां परार्घ्य अगरुचन्दनानां स्रजां च गन्धाः प्रववुः समन्तात् न चुक्रुषुः न अनृत्तमाः कश्चित् सभासदो नापि जज्वलुः उच्चैः संसिद्धार्थाः सर्वमेव उग्रवीर्याः भर्तुः सर्वे दद्रशुः च आननं ते स रावणः शस्त्रभृतां मनस्विनां महाबलानां समितौ मनस्वी तस्यां सभायां प्रभया चकाशे मध्ये वसूनामिव वज्रहस्तः। इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 11 सर्गः। सीतारामाभ्यां नमः। 12 सर्गः। सतां परिषदं कृष्णां समीज्य समितिञ्जयः प्रचोदयामास तदा प्रहस्तं वाहिनीपतिं सेनापते यथा ते स्युः कृतविद्याश्चतुर्विधाः योधा नगररक्षायां तथा व्यादेष्टुम् अर्हसि स प्रहस्तः प्रणीतात्मा चिकीर्षन् राजशासनं विनिक्षिपत् बलं सर्वं बहिरन्तश्च मन्दिरे ततो विनिक्षिप्य बलं सर्वं नगरगुप्तये प्रहस्तः प्रमुखे राज्ञः निशसाद जगाद च विहितं बहिरन्तश्च बलं बलवतः तव कुरुष्व अभिमनाः क्षिप्रं यद् अभिप्रेतमस्ति ते प्रहस्तस्य वच श्रुत्वा राज्ञा राजहितैषिणः सुख ईप्सुः सुहृदां मध्ये व्याजहार स रावणः प्रिय अप्रिये सुखे दुःखे लाभालाभे हिता अहिते धर्मकामार्थकृच्छ्रेषु यूयम् अर्हतवेदितुं सर्वकृत्यानि युष्माभिः सम् आरब्धानि सर्वदा मन्त्रकर्मनियुक्तानि न जातु विफलानि मे स सोमग्रहनक्षत्रैः मरुद्भिर्ह इव वासवः भवद्भिः अहम् अत्यर्थं वृतः श्रियम् अवाप्नुयाम् अहं तु खलु सर्वान् वः समर्थयितुम् उद्यतः कुम्भकर्णस्य तु स्वप्नात् न इमम् अर्थं अचोदयम् अयं हि सुप्तः षण्मासान् कुम्भकर्णः महाबलः सर्वशस्त्रभृतां मुख्यः स इदानीं समुत्थितः इयं च दण्डकारण्यात् रामस्य महिषीप्रिया रक्षोभिश्चरितः उद्देशात् आनीता जनकात्मजा सा मे न शय्याम् आरोढुम् इच्छति अलसगामिनी त्रिषु लोकेषु च अन्या मे न सीता सदृशी तथा तनुमद्यात् पृथुश्रोणी शरदिन्दुनिभ आनना हेमबिम्बनिभा सौम्या माया इव मय निर्मिता सुलोहिततलौ श्लक्ष्णौ चरणौ सुप्रतिष्ठितौ दृष्ट्वा ताम्रनखौ तस्याः दीप्यते मे शरीरजः हुताग्नेः अर्चिः सङ्काशां येनां सौरीमिव प्रभाम् उन्नसं विमलं वल्गो वदनं चारुलोचनं पश्यन् सद् अवशः तस्याः कामस्य वशमेयिवान् क्रोधहर्षसमानेन दुर्वर्णकरणेन च शोकसन्तापनित्येन कामेन कलुषीकृतः सा तु संवत्सरं कालं माम् अयाचत भामिनी प्रतीक्षमाणा भर्तारं राममायतलोचना तन्मया चारुनेत्रायाः प्रतिज्ञातं वचः शुभं श्रान्तो अहं सततं कामाद्यातो हय इव अध्वनि कथं सागरमक्षोभ्यं तरिष्यन्ति वनौकसः बहुसत्त्वजशाकीर्णं तौ वा दशरथात्मजौ अथवा कपिना एकेन कृतं नः कथनं महत् दुर्ज्ञेया कार्यगतयः ब्रूत यस्य यथामति मानुष्यात् नः भयं नास्ति तथापि तु विमृश्यताम् तदा देवासुरे युद्धे युष्माभिः सहितः अजयं ते मे भवन्तश्च तथा सुग्रीव प्रमुखान् हरीन् परे पारे समुद्रस्य पुरस्कृत्य नृपात्मजो सीतायाः पदवीं प्राप्य सम्प्राप्तौ वरुणालयम् अदेया च यथा सीता वद्यौ दशरथात्मजौ भवद्भिः मन्त्रयतां मन्त्रः सुनीतं स अभिधीयतां न हि शक्तिं प्रपश्यामि जगति अन्यस्य कस्यचित् सागरं वानरैः तीर्त्वा निश्चयेन जयो मम तस्य कामपरीतस्य निशम्य परिदेवितं कुम्भकर्णः प्रचुक्रोध वचनं च इदमब्रवीत् यदा तु रामस्य सलक्ष्मणस्य प्रसह्य सीता खलु सा इह आहृता सकृत्समीक्ष्यैव सुनिश्चितं तदा भजेत चित्तं यमुनेव यामुनं सर्वमेतत् महाराज कृतम्
अप्रतिमं तव विधीयेत सह अस्माभिः आदौ एव अस्य कर्मणः न्यायेन राजकार्याणि यः करोति दशानन न स संतप्यते पश्चात् निश्चितार्थं मतिः नृपः अनुपायेन कर्माणि विपरीतानि यानि च क्रियमाणानि दुष्यन्ति हविंषि अप्रयतेषु इव यः पश्चात् पूर्वकार्याणि कर्माणि अभिचिकीर्षति पूर्वं च अपरकार्याणि सः न वेद नय अनयौ चपलस्य तु कृत्येषु प्रसमीक्ष्य अधिकं बलं छिद्रम् अन्ये प्रपद्यन्ते क्रौञ्चस्य कम् इव द्विजाः त्वया इदं महत् आरब्धं कार्यम् अप्रतिचिन्तितं दृष्ट्या त्वां न अवदीत् रामः विषमिश्रम् इव आमिषं तस्मात् त्वया सम् आरब्धं कर्म हि अप्रतिमं परैः अहं समीकरिष्यामि हत्वा शत्रुंस्तव अनग अहम् उत्सादयिष्यामि शत्रुंस्तव निशाचर यदि शक्रः विवस्वन्तौ यदि पावक मारुतौ तौ अहं योधयिष्यामि कुबेर वरुणौ अपि गिरिमात्रशरीरस्य महापरिगयोधिनः नर्दतः तीक्ष्णदंष्ट्रस्य बिभीयात् वै पुरन्दरः पुनर्मांस द्वितीयेन शरेण निहनिष्यति ततो अहं तस्य पास्यामि रुद्रं कामम् आश्वस वदेन वै दाशरथेः सुखावहं जयं तव आहर्तुम् अहं यतिष्ये हत्वा च रामं सकलक्ष्मणेन कादामि सर्वान् हरियूतमुख्यान् रमस्वकामं पिब च अग्रयवारुणीं कुरुष्व कार्याणि हितानि विज्वरः मया तु रामे गमिते यमक्षयं चिराय सीतावशगा भविष्यति इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 12 सर्गः सीतारामाभ्यां नमः। 13 सर्गः रावणं क्रुद्धमाज्ञाय महापार्श्वः महाबलः मुहूर्तम् अनुसिञ्चिन्त्य प्राञ्जलिः वाक्यमब्रवीत् यः खलु अपि वनं प्राप्य मृगव्याळनिषेवितं न पिबेत् मधु सम्प्राप्य स नरः बालिशो भवेत् ईश्वरस्य ईश्वरः को हस्ति तव शत्रुनिबर्हण रमस्व सह वैदेह्या शत्रून् आक्रम्य मूर्धसु बलात् कुक्कुटवृत्तेन प्रवर्तस्य महाबल आक्रम्य सीतां वै तां भुङ्क्ष्व च रमस्व च लब्धकामस्य ते पश्चात् आगमिष्यति किं वयं प्राप्तम् आप्तकालं वा सर्वं प्रति विधास्यते कुम्भकर्णः सह अस्माभिः इन्द्रजित् च महाबलः प्रतेषितयितुं शक्तौ स वज्रम् अपि वज्रिणम् उपप्रदानं सान्त्वं वा भेदं वा कुशलैः कृतं सम् अतिक्रम्य दण्डेन सिद्धिम् अर्थेषु रोचये इह प्राप्तान् वयं सर्वान् शत्रूंस्तव महाबल वशे शस्त्रप्रतापेन करिष्यामः न संशयः एवमुक्तः तदा राजा महापार्श्वेन रावणः तस्य सम्पूजयन् वाक्यम् इदं वचनमब्रवीत् महापार्श्व निबोधत्वं रहस्यं किञ्चिदात्मनः चिरवृत्तं तदा आख्यास्ये यद अवाप्तं पुरामया पितामहस्य भवनं गच्छन्तीं पुञ्जिकस्थलां चञ्चूर्यमाणाम् अद्राक्षम् आकाशे अग्निशिखामिव सा प्रसह्य मया भुक्ता कृता विवसना ततः स्वयंभूः भवनं प्राप्ता लोलिता नलिनी यथा तच्च तस्य तथा मन्ये ज्ञातमासीत् महात्मनः अथ संकुपितः वेदा मामिदं वाक्यमब्रवीत् अद्य प्रभृति याम् अन्यां बलात् नारीं गमिष्यसि तदा ते शतता मूर्धा फलिष्यन्ति न संशयः इति अहं तस्य शापस्य भीतः प्रसवमेव तां न आरोहये बलात् सीतां वैदेहीं शयने शुभे सागरस्य इव मे वेगः मारुतस्य इव मे गतिः न एतद् दाशरथिः वेद हि आसादयति तेन मां को हि सिंहम् इव आसीनं सुप्तं गिरिगुहाशये क्रुद्धं मृत्युमिव आसीनं प्रबोधयितुम् इच्छति न मत्तः निर्गतान् बाणान् द्विजिह्वान् पन्नगानिव रामः पश्यति सङ्ग्रामे तेन माम् अभिगच्छति क्षिप्रं वज्रसमैः बाणैः शतदा कार्मुकच्युतैः रामम् आदीपयिष्यामि उल्काभिः इव कुञ्जरं तच्च अस्य बलम् आदास्ये बलेन महतावृतः उदितः सविता काले नक्षत्राणां प्रभामिव न वासवेन अपि सहस्रचक्षुषा युधास्मि
शक्यः वरुणेन वा पुनः मया तु इयं बाहुबलेन निर्जिता पुरा पुरी वैश्रवणेन पालिता। इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 13 सर्गः। सीतारामाभ्यां नमः। 14 सर्गः। निशाचरेन्द्रस्य निशम्य वाक्यं स कुम्भकर्णस्य च गर्जितानि विभीषणः राक्षसराजमुख्यम् उवाच वाक्यं हितमर्थयुक्तं वृतो हि बाह्वान्तरभोगराशिः चिन्ताविषः सुस्मिततीक्ष्णदंष्ट्रः पञ्चाङ्गुली पञ्चशिरः अतिकायः सीतामहा अहिः तव केन राजन् यावत् न लङ्कां सम् अभिद्रवन्ते बलिमुखाः पर्वतकूटमात्राः द्रंष्टायुधाश्चैव नकायुधाश्च प्रदीयतां दाशरथाय मैथिली यावन्न गृह्णाति शिरांसि बाणाः रामयीरिता राक्षसपुङ्गवानां वज्रोपमा वायुसमानवेगाः प्रदीयतां दाशरथाय मैथिली न कुम्भकर्ण इन्द्रजितौ च राजन् तथा महापार्श्वमहोदरौ वा निकुम्भकुम्भौ च तथा अतिकायः स्थातुं समर्थाः युधि राघवस्य जीवनस्तु रामस्य न मोक्ष्यसे त्वं गुप्तः सवित्रापि अथवा मरुद्भिः न वासवस्य अङ्गगतः न मृत्योः नभः न पाताळम् अनुप्रविष्टः निशम्य वाक्यं तु विभीषणस्य ततः प्रहस्तो वचनं बभाषे नः भयं विद्मन दैवतेभ्यः न दानवेभ्यः अपि अथवा कदाचित् न यक्षगन्धर्वमहोरगेभ्यः भयं न संख्ये पतग उरगेभ्यः कथं नु रामाद् भविता भयं नः नरेन्द्रपुत्र समरे कदाचित् प्रहस्तवाक्यं तु अहितं निशम्य विभीषणः राजहित अनुकाङ्क्षी ततो महार्तं वचनं बभाषे धर्मार्थकामेषु निविष्टबुद्धिः प्रहस्त राजा च महोदरश्च त्वं कुम्भकर्णश्च यथा अर्थजातं ब्रवीद रामं प्रति तन्न शक्यं यथा गतिः स्वर्गम् अधर्मबुद्धेः वदस्तु रामस्य मया त्वया च प्रहस्त सर्वैः अपि राक्षसैर्वा कथं भवेत् अर्थविशारदस्य महार्णवं तर्तुम् इव अप्लवस्य धर्मप्रधानस्य महारथस्य इक्ष्वाकुवंशप्रभवस्य राज्ञः पुरः अस्य देवाश्च तथाविधस्य कृत्येषु शक्तस्य भवन्ति मूढाः तीक्ष्णान तावत् तव कङ्कपत्रा दुरासदा राघव विप्रमुक्ताः भित्त्वा शरीरं प्रविशन्ति बाणाः प्रहस्ततेन एव विकत्तसे त्वं भित्त्वा न तावत् प्रविशन्ति कायं प्राणान्तिकाः ते अशनितुल्यवेगाः शिताशराः राघव विप्रमुक्ताः प्रहस्ततेनैव विकत्तसे त्वं न रावणः न अतिबलः त्रिशीर्षः न कुम्भकर्णस्य सुतो निकुम्भः न च इन्द्रजिद्दाशरथिं प्रवोढुं त्वं वारणे शक्रसमं समर्थः देवान्तको वापि नरान्तको वा तथा अतिकायो अतिरथो महात्मा अकम्पनश्च अद्रिसमानसारः स्थातुं न शक्ता युधि राघवस्य अयं च राजा व्यसन अभिभूतः मित्र अमित्रप्रतिमैः भवद्भिः अन्वास्यते राक्षसनाशनार्थे तीक्ष्णः प्रकृत्या हि असमीक्षकारी अनन्तभोगेन सहस्रमूर्धा नागेन भीमेन महाबलेन बलात् परिक्षिप्तम् इमं भवन्तः राजानमुच्छिप्य विमोचयन्तु यावद्धि केशग्रहणा सुहृद्भिः समेत्य सर्वैः परिपूर्णकामैः निगृह्य राजा परिरक्षितव्यः भूतैः यथा भीमबलैः गृहीतः सुवराणि राघवसागरेण सुवारिणा राघवसागरेण प्रच्छाद्यमानः तरसा भवद्भिः युक्तः तु अयं तारयितुं समेत्य काकुत्स्थपातालमुखे पतन् सः इदं पुरस्य अस्य स राक्षसस्य राज्ञश्च पथ्यं स सुहृज्जनस्य सम्यक् हि वाक्यं स्वमतं ब्रवीमि नरेन्द्रपुत्राय ददातु मैथिलीं परस्य वीर्यं स्वबलं च बुद्ध्वा स्थानं क्षयं चैव तथैव वृद्धिं तथा स्वपक्षे अपि अनुमृष्यत् बुद्ध्वा वदेत् क्षमं स्वामी हितं स मन्त्री। इति श्रीमद्रामायणे महावाल्मीकि आदिकाव्ये युद्धकाण्डे
चतुर्दश सर्गः सीतारामाभ्यां नमः। पञ्चदश सर्गः बृहस्पतेः तुल्यमतेः वर्चस्तत् निशम्य यत्नेन विभीषणस्य ततो महात्मा वचनं बभाषे तत्र इन्द्रजित् नैऋतयूतमुख्यः किं नाम ते तात कनिष्ठवाक्यम् अनर्थकं वै बहुभीतवच्च अस्मिन् कुले यो अपि भवेत् न जातः सो अपि ईदृशं नैव वदेत् न कुर्यात् सत्त्वेन वीर्येण पराक्रमेण धैर्येण शौर्येण च तेजसा च एककुले अस्मिन् पुरुषो विमुक्तः विभीषणः तात कनिष्ठ एषः किं नाम तौ मानुषराजपुत्रौ अस्माकमेकेन हि राक्षसेन सुप्राकृतेन अपि निहन्तुं एतौ शक्यौ कुतो भीषयसे स्म वीरो त्रैलोकनाथः ननु देवराजः शक्रः मया भूमितले निविष्टः भयार्पिताश्चापि दिशप्रपन्नाः सर्वे तदा देवगणा समग्राः ऐरावतः निस्वनम् उन्नदन् स निपातितः भूमितले मया तु विकृष्य दन्तौ तु मया प्रसह्य वित्रासिता देवगणाः समग्राः सोऽहं सुराणामपि दर्पहन्ता दैत्य उत्तमानाम् अपि शोककर्ता कथं नरेन्द्रात्मजयोः न शक्तः मनुष्ययोः प्राकृतयोः सुवीर्यः अथ इन्द्रकल्पस्य दुरासदस्य महौजसः तद् वचनं निशम्य ततो महार्तं वचनं बभाषे विभीषणः शस्त्रभृतां वरिष्ठः न तात मन्त्रे तव निश्चयो अस्ति बालस्त्वम् अद्यापि अविपक्वबुद्धिः तस्मात् त्वया अपि आत्मविनाशनाय वचो अर्थहीनं बहुविप्रलप्तं पुत्रप्रवादेन तु रावणस्य त्वम् इन्द्रजित् मुखः असि शत्रुः यस्य ईदृशं राघवतः विनाशं निशम्य मोहात् अनुमन्यसे त्वम् एव वद्यश्च सुदुर्मतिश्च स चापि वद्यः य इह आनयत्वां बालं दृढं साहसिकं च यो अद्य प्रावेशयन् मन्त्रकृतां समीपं मूढः अप्रगल्भः अविनय उपपन्नः तीक्ष्णस्वभावः अल्पमतिः दुरात्मा मूर्खस्त्वम् अत्यन्त सुदुर्मतिश्च त्वम् इन्द्रजित् बालतया ब्रवीषि को ब्रह्मदण्डप्रतिमप्रकाशात् अर्चिष्मतः कालनिकाशरूपान् सहेतबाणान् यमदण्डकल्पान् समक्षमुक्तान् युधि राघवेण धनानि रत्नानि सुभूषणानि वासांसि दिव्यानि मनीषचित्रान् सीतां च रामाय निवेद्य देवीं वसेम राजन् इह वीतशोकाः। इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे पञ्चदश सर्गः सीतारामाभ्यां नमः। षोडश सर्गः सुनिविष्टं हितं वाक्यं मुक्तवन्तं विभीषणम् अब्रवीत् परुषं वाक्यं रावणः कालचोदितः वसेत् सह स पत्नेन क्रुद्धेन आशीविषेण च न तु मित्रप्रवादेन संवसेत् शत्रुसेविना जानामि शीलं ज्ञातीनां सर्वलोकेषु राक्षस हृष्यन्ति व्यसनेषु एते ज्ञातीनां ज्ञातयः सदा प्रधानं साधकं वैद्यं धर्मशीलं च रक्षस ज्ञातयः अपि अवमन्यन्ते शूरं परिभवन्ति च नित्यम् अन्योन्यसंहृष्टाः व्यसनेषु आततायिनः प्रच्छन्नहृदयाः घोराः ज्ञातयः तु भयावहाः श्रूयन्ते हस्तिभिः गीताः श्लोकाः पद्मवने पुरा पाशहस्तान् नरान् दृष्ट्वा शृणुष्व गदतो मम न अग्निः अन्यानि शस्त्राणि न नख पाशा भयावहाः घोराः स्वार्थप्रयुक्तास्तु ज्ञातयः नख भयावहाः उपायम् एते वक्ष्यन्ति ग्रहणे न अत्र संशयः कृष्णात् भयात् ज्ञातिवयं कुक्कुटं विहितं च नः विद्यते गोषु सम्पन्नं विद्यते ज्ञातितः भयं विद्यते स्त्रीषु चापल्यं विद्यते ब्राह्मणे तपः ततो न इष्टम् इदं सौम्य यद् अहं लोकसत्कृतः ऐश्वर्यम् अभिजातश्च रिपूणां मूर्ध्नि च स्थितः यथा पुष्करपत्रेषु पतिताः तोयबिन्दवः न श्लेष्म अभिगच्छन्ति तथा
अनार्येषु सौहृदं यदा शरदि मेघानां सिञ्चतामपि गर्जतां न भवन्ति अम्बुसंक्लेदः तथा अनार्येषु सौहृदं यथा मधुकरः तर्षात् रसं विन्दन् न तिष्ठति तथा त्वमपि तत्रैव तथा अनार्येषु सौहृदं यथा मधुकरः तर्षात् काशपुष्पं पिबन्नपि रसमत्र न विन्देत तथा अनार्येषु सौहृदं यथा पूर्वं गजः स्नात्वा गृह्य हस्तेन वैरजः दूषयति आत्मनः देहं तथा अनार्येषु सौहृदं यो अन्यस्तु एवंविधं ब्रूयात् वाक्यम् एतत् निशाचर अस्मिन् मुहूर्ते न भवेत् त्वां तु दिक् कुलपांसन इत्युक्तः परुषं वाक्यं न्यायवादी विभीषणः उत्पपात गदापाणिः चतुर्भिः सह राक्षसैः अब्रवीच तदा वाक्यं जातक्रोधः विभीषणः अन्तरिक्षगतः श्रीमान् भ्राता वै राक्षसाधिपं स त्वं भ्रातो असि मे राजन् ब्रूहि मां यद् यद् इच्छसि ज्येष्ठः मान्यः पितृसमः न च धर्मपते स्थितः इदं हि परुषं वाक्यं न क्षमामि अग्रजस्य ते सुनीतं हितकामेन वाक्यमुक्तं दशानन न गृह्णन्ति अकृत आत्मानः कालस्य वशमागताः सुलभाः पुरुषाः राजन् सततं प्रियवादिनः अप्रियस्य च पत्यस्य वक्ता श्रोता च दुर्लभः बद्धं कालस्य पाशेन सर्वभूत अपहारिणः न नश्यन्तम् उपेक्षे त्वां प्रदीप्तं शरणं यथा दीप्तपावकसङ्काशैः शितैः काञ्चनभूषणैः न त्वम् इच्छामि अहं द्रष्टुं रामेण निहतं शरैः शूराश्च बलवन्तश्च कृत अस्त्राश्च नराहारणे काल अभिपन्नाः सीदन्ति यथा बालुकसेतवः तन्मर्शयतु यच्च उक्तं गुरुत्वात् हितम् इच्छता आत्मानं सर्वथा रक्ष पुरीं च इमां स राक्षसां स्वस्ति ते अस्तु गमिष्यामि सुखी भव मया विना निवार्यमाणस्य मया हितैषिणा न रोचते ते वचनं निशाचर परान्तकाले हि गतायुषो नराः हितं न गृह्णन्ति सुहृद्भिः ईरितम् इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 16 सर्गः सीतारामाभ्यां नमः। 17 सर्गः इत्युक्त्वा परुषं वाक्यं रावणं रावणानुजः आजगाम मुहूर्तेन यत्र रामः स लक्ष्मणः तं मेरुशिखर आकारं दीप्तम् इव शतह्रदां गगनस्थं महिस्ताः ते ददृशुः वानराधिपाः ते चापि अनुचराः तस्य 4 भीमविक्रमाः ते अपि वर्मायुध उपेताः भूषण उत्तमभूषिताः स च मेघ अचलप्रख्यः वज्रायुध समप्रभः वरायुधधरः वीरः दिव्य आभरणभूषितः तम् आत्मपञ्चमं दृष्ट्वा सुग्रीवः वानराधिपः वानरैः सह दुर्दर्शः चिन्तयामास बुद्धिमान् चिन्तयित्वा मुहूर्तं तु वानरांस्तान् उवाचः हनुमत्प्रमुखान् सर्वान् इदं वचनमुत्तमम् एष सर्वायुध उपेतश्च चतुर्भिः सह राक्षसः अभ्येति पश्यध्वम् अस्मान् हन्तुं न संशयः सुग्रीवस्य वच श्रुत्वा सर्वे ते वानरोत्तमाः सालान् उद्यम्य शैलांश्च इदं वचनमब्रुवन् शीघ्रं व्यादिशत नः राजन् वदाय येषां दुरात्मना निपतन्ति हता यावत् धरण्याम् अल्पचेतनाः तेषां सम्भाषणमाणानाम् अन्योन्यं च विभीषणः उत्तरं तीरमासाद्य कस्तः एव व्यतिष्ठत स उवाच महाप्राज्ञः स्वरेण महता महान् सुग्रीवं तांश्च सम्प्रेक्ष्य कस्त एव विभीषणः रावणः नाम दुर्वृत्तः राक्षसः राक्षसेश्वरः तस्य अहम् अनुजः भ्राता विभीषण इति श्रुतः तेन सीता जनस्थानात् कृता हत्वा जटायुषं रुद्धा च विवशादीना राक्षसीभिः सुरक्षिता तम् अहं हेतुभिः वाक्यैः विविधैश्च न्यदर्शयम् साधु निर्यात्यतां सीता रामाय इति पुनः स च न प्रतिजग्राह रावणः कालचोदितः उच्यमानं हितं वाक्यं विपरीत इव औषधं सो अहं परुषितः तेन दासवत् च अवमानितः त्यक्त्वा पुत्रांश्च दारांश्च राघवं शरणं गतः निवेदयत मां क्षिप्रं राघवाय महात्मने सर्वलोकशरण्याय विभीषणम् उपस्थितम् एतत्तु वचनं श्रुत्वा सुग्रीवः लघुविक्रमः लक्ष्मणस्य अग्रतः रामं सम्रब्धम् इदमब्रवीत् प्रविष्टः शत्रुसैन्यं हि प्राप्तः शत्रुः अतर्कितः निहन्यात् अन्तरं लब्ध्वा उलूकः वायसान् इव
मन्त्रे व्यूहे नये चारे युक्तः भवितुमर्हसि वानराणां च भद्रं ते परेषां च परन्तप अन्तर्धानगता हि ये ते राक्षसाः कामरूपिणः शूराश्च निकृतिज्ञाश्च तेषां जातु न विश्वसेत् प्रणदि राक्षसेन्द्रस्य रावणस्य भवेत् अयम् अनुप्रविश्य सो अस्मासु भेदं कुर्यात् न संशयः अथवा स्वयमेव एष छिद्रम् आसाद्य बुद्धिमान् अनुप्रविश्य विश्वस्ते कदाचित् प्रहरेतपि मित्र अटवी बलं चैव मौलभृत्य बलं तथा सर्वमेतद् बलं ग्राह्यं वर्जयित्वा द्विषद्बलं प्रकृत्या राक्षसः हि एष भ्राता अमित्रस्य वै प्रभो आगतश्च रिपुः साक्षात् कथम् अस्मिंश्च विश्वसेत् रावणस्य अनुजः भ्राता विभीषण इति श्रुतः चतुर्भिः सह रक्षोभिः भवन्तं शरणं गतः रावणेन प्रणीतं हि तम् अवेहि विभीषणं तस्य अहं निग्रहं मन्ये क्षमं क्षमवतां वर राक्षसः जिह्मया बुद्ध्या सन्दिष्टः अयम् इह आगतः प्रहर्तुं मायया चण्डः विश्वस्ते त्वयि च अनग बध्यतां येष तीव्रेण दण्डेन सचिवैः सह रावणस्य नृशंसस्य भ्राता हि एष विभीषणः एवमुक्त्वा तु तं रामं संरब्धः वाहिनीपतिः वाक्यज्ञः वाक्यकुशलं ततो मौनम् उपागमत् सुग्रीवस्य तु तद्वाक्यं श्रुत्वा रामः महाबलः समीपस्थान् उवाच इदं हनुमत्प्रमुखान् कपीन् यदुक्तं कपिराजेन रावण अवरजं प्रति वाक्यं हेतुमत् अर्थ्यर्थं भवद्भिः अपि च श्रुतं सुहृदाम् अर्थकृष्णेषु युक्तं बुद्धिमता सदा समर्थेन उपसन्देष्टुं शाश्वतीं भूतिमिच्छता इति एवं परिपृष्टाः ते स्वं मतम् अतन्द्रिताः स उपचारं तदा रामम् ऊचुः प्रियचिकीर्षवः अज्ञातं नास्ति ते किञ्चित् त्रिषु लोकेषु राघव आत्मानं पूजयन् राम पृच्छसि अस्मान् सुहृत्तया त्वं हि सत्यव्रतः शूरः धार्मिकः दृढविक्रमः परीक्ष्यकारी स्मृतिमान् निष्ठिष्टात्मा सुहृत्सु च तस्माद् एकशः तावद् ब्रुवन्तो सचिवाः तव हेतुतः मतिसम्पन्नाः समर्थाश्च पुनः पुनः इत्युक्ते राघवाय अथ मतिमान् अङ्गदः अग्रतः विभीषण परीक्षार्थम् उवाच वचनं हरिः शत्रोः सकाशात् सम्प्राप्तः सर्वथा तर्क्य एव हि विश्वसनीयः सहसा न कर्तव्यः विभीषणः चादयित्वा आत्मभावं हि चरन्ति षडबुद्धयः प्रहरन्ति च रन्ध्रेषु सो अनर्थः सुमहान् भवेत् अनर्थौ विनिश्चित्य व्यवसायं भजेतः गुणतः संग्रहं कुर्यात् दोषतस्तु विसर्जयेत् यदि दोषः महान् तस्मिन् त्यज्यताम् अविशङ्कितं गुणान्त्वापि बहून् ज्ञात्वा संग्रहः क्रियतां नृप शरभस्तु अद्य निश्चित्य सार्थं वचनम् अब्रवीत् क्षिप्रम् अस्मिन् नरव्याघ्रचारः प्रतिविधीयतां प्रणिधाय हि चारेण यतावत् सूक्ष्मबुद्धिना परीक्ष्य च ततः कार्यः यथा न्यायं परिग्रहः जाम्बवांस्तु अथ सम्प्रेक्ष्य शास्त्रबुद्ध्या विचक्षणः वाक्यं विज्ञापयामास गुणवद्दोषवर्जितं वैरात् च पापात् च राक्षसेन्द्रात् विभीषणः आदेशकाले सम्प्राप्तः सर्वथा शङ्क्यताम् अयं ततो मैन्दस्तु सम्प्रेक्ष्य नय अपनय कोविदः वाक्यं वचनसम्पन्नः बभाषे हेतुमत्तरम् अनुजः नाम तस्य एष रावणस्य विभीषणः पृच्छतां मधुरेण अयं शनैः नरपतीश्वर भावमस्य तु विज्ञाय तत्त्वतः तं करिष्यसि यदि न दुष्टः वा बुद्धिपूर्वं नरषभ अथ संस्कारसम्पन्नः हनुमान् सचिवोत्तमः उवाच वचनं श्लक्ष्णम् अर्थवत् मधुरं लघु न भवन्तं अतिश्रेष्ठं समर्थं वदतां वरम् अतिशाययितुं शक्तः बृहस्पतिः अपि ब्रुवन् न वादात् न अपि सङ्घर्षात्
आधिक्यात् न च कामतः वक्ष्यामि वचनं राजन् यथार्थं रामगौरवात् अर्थ अनर्थनिमित्तं हि यदुक्तं सचिवैः तव तत्र दोषं प्रपश्यामि क्रिया न हि उपपद्यते हृदे नियोगात् सामर्थ्यम् अवबोद्धुं न शक्यते सहसा विनियोगो अपि दोषवान् प्रतिभाति मे चारप्रणिहितं युक्तं यदुक्तं सचिवैः तव अर्थस्य असम्भवात् तत्र कारणं न उपपद्यते आदेशकाले सम्प्राप्तः इति अयं यद् विभीषणः विवक्षा तत्र मे अस्ति इयं तां निबोध यथामति एष देशश्च कालश्च भवति इह यथा तथा पुरुषं प्राप्य तथा दोषगुणौ अपि दौरात्म्यं रावणे दृष्ट्वा विक्रमं च यथा तथा त्वयि युक्तम् आगमनं हि अत्र सदृशं तस्य बुद्धितः अज्ञातरूपैः पुरुषैः स राजन् पृच्छताम् इति यद् उक्तम् अत्र वै मे प्रेक्षा काचिदस्ति समीक्षिता पृच्छ्यमानः विशङ्केत सहसा बुद्धिमान् वचः तत्र मित्रं प्रदुष्येत मिथ्या पृष्ठं सुखागतम् अशक्यं सहसा राजन् भावः बोद्धुं परस्य वै अन्तरेण स्वैरैः भिन्नैः नैपुण्यं पश्यतां वृषं न तु अस्य ब्रुवतः जातु लक्ष्यते दुष्टभावता प्रसन्नं वदनं चापि तस्मात् मे नास्ति संशयः अशङ्कितमतिः स्वस्थः न षटः परिसर्पति न च अस्य दुष्टवागस्ति तस्मात् मे नास्ति संशयः आकारश्चाद्यमानो अपि न शक्यः विनिगूहितुं बलात् हि विवृणोति इव भावम् अन्तर्गतं नृणां देशकाल उपपन्नं च कार्यं कार्यविदाम्बर सफलं कुरुते क्षिप्रं प्रयोगेण अभिसंहितम् उद्योगं तव सम्प्रेक्ष्य मिथ्यावृतं च रावणं वालिनं च हतं श्रुत्वा सुग्रीवं च अभिषेचनं राज्यं प्रार्थ्यमानस्तु बुद्धिपूर्वम् इह आगतः एतावत्तु पुरस्कृत्य युज्यते तस्य संग्रहः यथाशक्ति मया उक्तं तु राक्षसस्य आर्जवं प्रति प्रमाणं त्वं हि शेषस्य श्रुत्वा बुद्धिमतां वर इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 17 सर्गः सीतारामाभ्यां नमः 18 सर्गः अथ रामः प्रसन्नात्मा श्रुत्वा वायुसुतस्य प्रत्यभाषत दुर्दर्शः श्रुतवान् आत्मनि स्थितं ममापि च विवक्षा अस्ति काचित् प्रति विभीषणं श्रोतुमिच्छामि तत्सर्वं भवद्भिः श्रेयसी स्थितैः मित्रभावेन सम्प्राप्तं न त्यजेयं कथञ्चन दोषो यद्यपि तस्य स्यात् सताम् एतत् अगर्हितं सुग्रीवः तु अथ तद्वाक्यम् आभाष्य च विमृश्य च ततः शुभतरं वाक्यम् उवाच हरिपुङ्गव स दुष्टः वापि अदुष्टः वा किमेष रजनीचर ईदृशं व्यसनं प्राप्तं भ्रातरं यः परित्यजेत् को नाम स भवेत् तस्य यम् एष न परित्यजेत् वानराधिपतेः वाक्यं श्रुत्वा सर्वान् उदीर्ष्यतु ईषद् उत्स्मयमानः तु लक्ष्मणं पुण्यलक्षणम् इति होवाच काकुत्स्थः वाक्यं सत्यपराक्रमः अनधीत्य च शास्त्राणि वृद्धान् अनुपसेव्य च न शक्यम् ईदृशं वक्तुं यदुवाच हरीश्वरः अस्ति सूक्ष्मतरं किञ्चित् यथा अत्र प्रतिभाति मा प्रत्यक्षं लौकिकं चापि वर्तते सर्वराजसु अमित्राः तत्कुलीनाश्च प्रअतिदेश्याश्च कीर्तिताः व्यसनेषु प्रकर्तारः तस्मात् अयमिह आगतः अपापाः तत्कुलीनाश्च मानयन्ति स्वकान्हितान् एष प्रायः नरेन्द्राणां शङ्कनीयः तु शोभनः यस्तु दोषः त्वया प्रोक्तः हि आधाने अरिबलस्य च तत्र ते कीर्तयिष्यामि यथा शास्त्रम् इदं शृणु न वयं तत्कुलीनाश्च राज्यकाङ्क्षी च राक्षसः पण्डिता हि भविष्यन्ति तस्मात् ग्राह्यः विभीषणः अव्यग्राश्च प्रहृष्टाश्च न भविष्यन्ति सङ्गताः
प्राणदश्च महान् एषः अन्योन्यस्य भयमागतम् इति भेदं गमिष्यन्ति तस्मात् ग्राह्यः विभीषणः न सर्वे भ्रातरः ताता भवन्ति भरतोपमाः मद्विदा वा पितुः पुत्राः सुहृदः वा भवद्विदाः एवमुक्तस्तु रामेण सुग्रीवः सह लक्ष्मणः उत्थाय इदं महाप्राज्ञः प्रणतः वाक्यमब्रवीत् रावणेन प्रणिहितं तम् अवेहि निशाचरं तस्य अहं निग्रहं मन्ये क्षमं क्षमवतां वर राक्षसः जिह्मया बुद्ध्या सन्दिष्टः अयमिह आगतः प्रकर्तुं त्वयि विश्वस्ते मयि च वा अनग लक्ष्मणे वा महाबाहो न स वद्यः सचिवैः सह रावणस्य नृशंसस्य भ्राता हि एष विभीषणः एवमुक्त्वा रघुश्रेष्ठं सुग्रीवः वाहिनीपतिः वाक्यज्ञः वाक्यकुशलं ततो मौनम् उपागमत् स सुग्रीवस्य तद्वाक्यं रामः श्रुत्वा विमर्श च ततः शुभतरं वाक्यम् उवाच हरिपुङ्गवं स दुष्टः वापि अदुष्टः वा किम् एष रजनीचरः सूक्ष्मम् अपि अहितं कर्तुं मम शक्तः कथञ्चन पिशाचान् दानवान् यक्षान् पृथिव्यां चैव राक्षसान् अङ्गुल्य अग्रेण तान् हन्यामि इच्छन् हरिगणेश्वर श्रूयते हि कपोतेन शत्रुः शरणमागतः अर्चितश्च यथा न्यायं स्वैः च मांसैः निमन्त्रितः स हि तं प्रति जग्राह भार्या हर्तारमागतं कपोतः वानरश्रेष्ठ किं पुनर्मद्विदः जनः ऋषेः कण्वस्य पुत्रेण कण्डुना परमऋषिणा शृणु गाथा पुरा गीता धर्मिष्ठा सत्यवादिना बद्ध अञ्जलिपुटं दीनं याचन्तं शरणागतं न हन्यात् आनृशंस्यार्थम् अपि शत्रुं परन्तप आर्तो वा यदि वा दृप्तः परेषां शरणं गतः हरिः प्राणान् परित्यज्य रक्षितव्य कृतात्मना स चेद् भयात् वा मोहात् वा कामात् वापि न रक्षति स्वया शक्त्या यथा न्यायं तत् पापं लोकगर्हितं विनष्टः पश्यतः तस्य रक्षिणः शरणं गतः आनाय सुकृतं तस्य सर्वं गच्छेद् अरक्षितः एवं दोषः महानत्र प्रपन्नानाम् अरक्षणे अस्वर्ग्यं च अयशस्यं च बलवीर्यविनाशनं करिष्यामि यथार्थं तु खण्डोः वचनमुत्तमं धर्मिष्ठं च यशस्यं च स्वर्ग्यं स्यात्तु फलोदये सकृदेव प्रपन्नाय तवास्मि इति च याचते अभयं सर्वभूतेभ्यः ददामि एतद् व्रतं मम आनय येनं हरिश्रेष्ठ दत्तम् अस्य अभयं मया विभीषणः वा सुग्रीव यदि वा रावणः स्वयं रामस्य तो वच श्रुत्वा सुग्रीवः प्लवगेश्वरः प्रत्यभाषत काकुत्स्थं सौहार्देन अभिपूरितः किम् अत्र चित्रं धर्मज्ञ लोकनाथ शिखामणे यत् त्वम् आर्यं प्रभाषेताः सत्त्ववान् सत्पथे स्थितः मम च अपि अंतरात्मा अयं शुद्धं वेति विभीषणम् अनुमानात् च भावात् च सर्वतः परीक्षितः तस्मात् क्षिप्रं सः अस्माभिः तुल्यः भवतु राघव विभीषणः महाप्राज्ञः सखित्वं च अभ्युपैतु नः ततस्तु सुग्रीववच निशम्य तत् हरीश्वरेण अभिहितं नरेश्वरः विभीषणेन आशु जगाम संगमं पतत्रिराजेन यथा पुरन्दरः इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 18 सर्गः सीतारामाभ्यां नमः। 19 सर्गः राघवेण अभये दत्ते सन्नतः रावणानुजः विभीषणः महाप्राज्ञः भूमिं समवलोकयत् खात् पपात अवनिं हृष्टः भक्तैः अनुचरः सः स तु रामस्य धर्मात्मा निपपात विभीषणः पादयोः निपपात अथ चतुर्भिः सह राक्षसैः अब्रवीच तदा वाक्यं रामं प्रति विभीषणः धर्मयुक्तं च युक्तं च साम्प्रतं सम्प्रहर्षणम् अनुजः रावणस्य अहं तेन च अस्मि अवमानितः भवन्तं सर्वभूतानां शरण्यं शरणं गतः परित्यक्ता मया लङ्का मित्राणि च धनानि च भवद्गतं हि मे राज्यं जीवितं च सुखानि च तस्य तद्वचनं श्रुत्वा रामो वचनमब्रवीत् वचसा सान्त्वयित्वा येनं लोचनाभ्यां पिबन्निव आख्याहि मम तत्त्वेन राक्षसानां बलाबलम् एवमुक्तं तदा रक्षः रामेण अक्लिष्टकर्मणा रावणस्य बलं सर्वम् आख्यातुम् उपचक्रमे अवध्यः सर्वभूतानां गन्धर्व उरगपक्षिणां राजपुत्र दशग्रीवः वरदानात् स्वयंभुवः
रावण अनन्तरः भ्राता मम ज्येष्ठश्च वीर्यवान् कुम्भकर्णः महातेजाः शक्रप्रतिबलः युधि रामसेनापतिः तस्य प्रहस्तः यदि ते श्रुतः कैलासे येन समरे मणिभद्रः पराजितः बद्धगोदाङ्गुलित्राणः तु अवद्य कवचः युधि धनुराधाय यः तिष्ठन् अदृश्यः भवति इन्द्रजित् सङ्ग्रामे सुमहद्व्यूहे तर्पयित्वा हुताशनम् अन्तर्धानगतः श्रीमान् इन्द्रजित् हन्ति राघव महोदर महापार्श्वो राक्षसश्च अपि अकम्पनः अनीकपाः तु तस्य एते लोकपालसमायुधि दशकोटिसहस्राणि राक्षसां कामरूपिणां मांसशोणितभक्ष्याणां लङ्कापुरनिवासिनां स तैः तु सहितः राजा लोकपालान् अयोदयत् सह देवैः तु ते भग्नाः रावणेन दुरात्मना विभीषणस्य तु वचस्तश्रुत्वा रघुसत्तमः अन्वीक्ष्य मनसा सर्वम् इदं वचनमब्रवीत् यानि कर्म अपदानानि रावणस्य विभीषण आख्यातानि च तत्त्वेन हि अवगच्छामि तानि अहं हत्वा दशग्रीवं स प्रहस्तं सह आत्मजं राजानं त्वां करिष्यामि सत्यमेतत् शृणोतु मे रसातलं वा प्रविशेत् पातालं वापि रावणः पितामह सकाशं वा न मे जीवन् विमोक्ष्यते अहत्वा रावणं सङ्ख्ये स पुत्रजनबान्धवम् अयोध्यां न प्रवेक्ष्यामि त्रिभिः तैः भ्रातृभिः शपे श्रुत्वा तु वचनं तस्य रामस्य अक्लिष्टकर्मणः शिरसा आवन्द्य धर्मात्मा वक्तुम् एवं प्रचक्रमे राक्षसानां वधे साह्यं लङ्कायाश्च प्रदर्शने करिष्यामि यथा प्राणं प्रवेक्ष्यामि च वाहिनी इति ब्रुवाणं रामः तु परिष्वज्य विभीषणम् अब्रवीत् लक्ष्मणं प्रीतः समुद्रात् जलम् आनय तेन च इमं महाप्राज्ञम् अभिषिञ्च विभीषणं राजानं राक्षसां क्षिप्रं प्रसन्ने मयि मानद एवमुक्तस्तु सौमित्रिः अभ्यषिञ्चत् विभीषणं मध्ये वानरमुख्यानां राजानं राजशासनात् तं प्रसादं तु रामस्य दृष्ट्वा सद्यः प्लवङ्गमाः प्रचुक्रुषुः महात्मानं साधु साधु इति च अब्रवीच हनुमांश्च सुग्रीवश्च विभीषणं कथं सागरम् अक्षोभ्यं तराम वरुणालयं सैन्यैः परिवृताः सर्वे वानराणां महौजसाम् उपायैः अभिगच्छाम यथा नदनदीपतिं तराम तरसा सर्वं स सैन्या वरुणालयम् एवमुक्तस्तु धर्मात्मा प्रत्युवाच विभीषणः समुद्रं राघवो राजा शरणं गन्तुमर्हति कानितः सगरेण अयम् अप्रमेयः महोदधिः कर्तुमर्हति रामस्य ज्ञातेः कार्यमहोदधिः एवं विभीषण उक्तः राक्षसेन विपश्चिता आजगाम अथ सुग्रीवः यत्र रामः स लक्ष्मणः ततश्च आख्यातुमारेभे विभीषणवचः शुभं सुग्रीवः विपुलग्रीवः सागरस्य उपवेशनं प्रकृत्या धर्मशीलस्य रामस्य अस्य अपि अरोचत स लक्ष्मणं महातेजाः सुग्रीवं च हरीश्वरं सत्क्रियार्थं क्रियादक्षं स्मितपूर्वम् अभाषत विभीषणस्य मन्त्रो अयं मम लक्ष्मण रोचते सुग्रीवः पण्डितः नित्यं भवान् मन्त्रविचक्षणः उभाभ्यां सम्प्रदार्य अर्थं रोचते यत्तद् उच्यताम् एवमुक्तौ ततो वीरौ उभौ सुग्रीवलक्ष्मणौ समुदाचारसंयुक्तम् इदं वचनम् ऊचतुः किमर्थं नौ नरव्याघ्र न रोचिष्यति राघव विभीषणेन यत्तु उक्तम् अस्मिन् काले सुखावहम् अबुद्ध्वा सागरे सेतुं घोरे अस्मिन् वरुणालये लङ्का न आसादितुं शक्या स इन्द्रैः अपि सुरासुरैः अलं काल अत्ययं कृत्वा सागरः अयं नियुज्यतां यथा सैन्येन गच्छाम पुरीं रावणपालिताम् मुक्तः कुशास्तीर्णे तीरे नदनदीपतेः संविवेश तदा रामः
वेद्याम् इव हुताशनः। इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे एकोनविंशः सर्गः। सीतारामाभ्यां नमः। विंशः सर्गः। ततो निविष्टां द्विजिनीं सुग्रीवेण अभिपालितां ददर्श राक्षसः अभ्येत्य शार्दूलः नाम वीर्यवान् क्षारः राक्षसराजस्य रावणस्य दुरात्मनः। तां दृष्ट्वा सर्वतो अव्यग्रां प्रतिगम्य स राक्षसः आविश्य लङ्कां वेगेन राजानमिदमब्रवीत्। एष वै वानरऋक्ष ओगः लङ्कां सम् अभिवर्तते। अगाधश्च अप्रमेयश्च द्वितीय इव सागरः। पुत्रौ दशरथस्य इमौ भ्रातरौ रामलक्ष्मणौ उत्तमौ रूपसम्पन्नौ सीतायाः पदमागतौ। एतौ सागरमासाद्य सन्निविष्टौ महाद्युते। फलं च आकाशमावृत्य सर्वतो दशयोजनं तत्त्वभूतं महाराज क्षिप्रं वेदितुमर्हसि। तव दूता महाराज क्षिप्रम् अर्हन्ति वेदितुम्। उपप्रदानं सान्त्वं वा भेदो वा अत्र प्रयुज्यतां। शार्दूलस्य वचः श्रुत्वा रावणः राक्षसेश्वरः उवाच सहसा व्यग्रः सम्प्रदार्य अर्थम् आत्मनः। शुकं साधु तदा रक्षः वाक्यम् अर्थविदां परं। सुग्रीवं ब्रूहि गत्वा आशु राजानं वचनात्मः। यथा सन्देशमक्लीबं श्लक्ष्णया परया गिरा। त्वं वै महाराजकुलप्रसूतः महाबलश्च रुच्छरजः सुतश्च न कश्चन अर्थः तव नास्ति अनर्थः। तथापि मे भ्रातृसमो हरीश। अहं यदि अहरं भार्यां राजपुत्रस्य धीमतः किं तत्र तव सुग्रीव किष्किन्धां प्रतिगम्यतां। न हि इयं हरिभिः लङ्का प्राप्तुं शक्या कथञ्चन। देवैः अपि स गन्धर्वैः किं पुनर्नरवानरैः। स तदा राक्षसेन्द्रेण सन्दिष्टः रजनीचरः। शुकः विहङ्गमो भूत्वा तूर्णमाप्लुत्य च अम्बरं स गत्वा दूरमध्वानम् उपरि सागरं संस्थितः हि अम्बरे वाक्यं सुग्रीवम् इदमब्रवीत्। सर्वमुक्तं यदा आदिष्टं रावणेन दुरात्मना तत्प्रापयन्तं वचनं तूर्णमाप्लुत्य वानराः प्रापद्यन्त तदा क्षिप्रं लोप्तुं हन्तुं च मुष्टिभिः। सर्वैः प्लवङ्गैः प्रसवं निगृहीतः निशाचरः। गगनाद्भूतले च आशु प्रतिगृह्य अवतारितः। वानरैः पीड्यमानस्तु शुकः वचनम् अब्रवीत्। न दूतान् ग्नन्ति काकुस्थ वार्यन्तां साधु वानराः। यस्तु हित्वा मतं भर्तुः स्वमतं सम्प्रदारयेत्। अनुक्तवादी दूतः सन् स दूतो वधम् अर्हति। शुकस्य वचनं रामः श्रुत्वा तु परिदेवितम् उवाच मा अवदिष्ठ इति ज्ञतः शाखामृग ऋषभान्। स च तत्र लघुः भूत्वा हरिभिः दर्शिते अभये अन्तरिक्षे स्थितः भूत्वा पुनर्वचनमब्रवीत्। सुग्रीव सत्त्वसम्पन्न महाबलपराक्रम किं मया खलु वक्तव्यः रावणो लोकरावणः। स एव उक्तः प्लवगाधिपः तथा प्लवङ्गमानं वृषभः महाबलः। उवाच वाक्यं रजनीचरस्य चारं शुकं शुद्धम् अधीनसत्त्वः। न मे असि मित्रं न तथा अनुकम्प्यः न च उपकर्ता असि न मे प्रियो असि। अरिश्च रामस्य सहानुबन्धः ततो असि बालीव वदार्हः बद्यः। निहन्मि अहं त्वां ससुतं सबन्धुं स ज्ञातिवर्गं रजनीश्चरेश। लङ्कां च सर्वां महता बलेन सर्वैः करिष्यामि समेत्य भस्म। न मोक्षसे रावण राघवस्य सुरैः सह इन्द्रैः अपि मूढगुप्तः। अन्तर्हितः सूर्यपथं गतो अपि तथैव पातालम् अनुप्रविष्टः। गिरीश पादाम्बुजसङ्गतो वाहतोऽसि रामेण सह अनुजः त्वं। तस्य ते त्रिषु लोकेषु न पिशाचं न राक्षसं त्रातारं न अनुपश्यामि न गन्धर्वं न च असुरम्। अवधीः त्वं जरावृद्धं गृध्रराजं जटायुषं। किं नो ते राम सान्निध्ये सकाशे लक्ष्मणस्य च हृता सीता विशालाक्षी। यां त्वं गृह्य न बुध्यसे महाबलं महात्मानं दुरादर्शं सुरैरपि। न बुध्यसे रघुश्रेष्ठं यस्ते प्राणान् हरिष्यति। ततो अब्रवीत् बालिसुतः अपि अङ्गदः हरिसत्तमः। न यूयं दूतः महाराज चारकः प्रतिभाति मे। तुलितं हि बलं सर्वम् अनेन तव निष्ठिता। गृह्यतां मा गमन् लङ्काम् एतद्धि मम रोचते। ततो राज्ञा समादिष्टाः समुत्पत्य वलीमुखाः जगृहुश्च भवन्तुश्च
विलपन्तम् अनाथवत् शुकः तो वानरैश्चण्डैः तत्र तैः प्रपीडितः व्याचुक्रोश महात्मानं रामं दशरथात्मजं लुप्यते मे बलात् पक्षौ भिद्यते मे तथा अक्षिणी यां च रात्रिं मरिष्यामि जाये रात्रिं च याम्यहम् एतस्मिन्नन्तरे काले यन्मया हि अशुभं कृतं सर्वं तद् उपपद्येत जह्यां चेद् यदि जीवितुं न अघातयत् तदा रामः श्रुत्वा तत् परिदेवितं वानरान् अब्रवीत् रामः मुच्यतां दूत आगतः इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 20 सर्गः। सीतारामाभ्यां नमः।